यस्य स्थिता राधा श्रेष्ठ यस्यास्ति वक्षसि। वृन्दावनविहारन्तं श्रीकृष्णं हृदि चिन्तये। लिखामि सहजानन्दस्वामी सर्वान् निजाश्रितान् नानादेशस्थितान् शिक्षापत्रिं वृत्तालयस्थितः। भ्रात्रो रामप्रतापेच्छा रामयोर्धर्मजन्मनोः यावयोध्या प्रसादाख्य रघुवीराभिधौ सुतौ। मुकुन्दानन्दमुख्याश्च नैष्टिका ब्रह्मचारिणः गृहस्थाश्च मया रामभट्टाध्याये मदाश्रयाः। सधवा विधवायोषा याश्च मच्छिष्यतां गताः। मुक्तानन्दादयो ये स्युः साधवश्चाखिलायपि स्वधर्मरक्षिकामेतैः सर्वैर्वाच्या सदाशिषः। श्रीमन्नारायण स्मृत्या सहिताः शास्त्रसम्मताः। एकाग्रेणैव मनसा पत्रीलेखः सहेतुकः अवधार्योऽयमखिलैः सर्वजीवहितावहः। ये पालयन्ति मनुजाः सच्छास्त्रप्रतिपादितान् सदाचारान् सदा तेऽत्र परत्र च महासुखाः। तानुलङ्घ्यात्र वर्तन्ते ये तु स्वैरं कुबुद्धयः त इहामुत्र च महत् लभन्ते कष्टमेव हि। अतो भवद्भिर्मच्छिष्यैः सावधानतयाखिलैः प्रीत्यैतामनुसृत्यैव वर्तितव्यं निरन्तरम्। कस्यापि प्राणिनो हिंसा नैव कार्यात्र मामकैः। सूक्ष्मयूकामत्पुणादेरपि बुद्ध्या कदाचन देवता पितृयागार्थमप्यजादेश्च हिंसनम्। न कर्तव्यमहिंसैव धर्मः प्रोक्तोऽस्ति यन्महान्। स्त्रिया धनस्य वा प्राप्त्यै साम्राज्यस्य च वा क्वचित् मनुष्यस्य तु कस्यापि हिंसा कार्या न सर्वथा। आत्मघातस्तु तीर्थेऽपि न कर्तव्यश्च न क्रुधा। अयोग्याचरणात् क्वापि न विशोद्बन्धनादिना। न भक्ष्यं सर्वथा मांसं यज्ञशिष्टमपि क्वचित् न पेयं च सुरामद्यमपि देवनिवेदितम्। अकार्याचरणे क्वापि जाते स्वस्य परस्य वा अङ्गच्छेदो न कर्तव्यः शस्त्राद्यैश्च क्रुधापि वा। स्तेन कर्म न कर्तव्यं धर्मार्थमपि केनचित् सस्वामिकाष्ठपुष्पादि न ग्राह्यं तदनग्नया। व्यभिचारो न कर्तव्यः पुंभिः स्त्रीभिश्च माश्रितैः। द्युतादिव्यसनं त्याज्यं नाद्यं भङ्गादिमादकम्। अग्राह्यानेन पक्वं यदन्नं तदुदकं च न। जगन्नाथपुरोऽन्यत्र ग्राह्यं कृष्णप्रसाद्यपि। मिथ्यापवादः कस्मिंश्चिदपि स्वार्थस्य सिद्धये। नारोप्यो नापशब्दाश्च भाषणीया कदाचन। देवतातीर्थविप्राणां साध्वीनां च सतामपि। वेदानां च न कर्तव्या निन्दा श्रव्या न च क्वचित्। देवतायै भवेद्यस्यै सुरामांसनिवेदनम्। यत्पुरोजादिहिंसा च न भक्ष्यं तन्निवेदितम्। दृष्ट्वा शिवालयादीनि देवागाराणि वर्त्मनि प्रणम्य तानि तद्दैव दर्शनं कार्यमादरात्। स्ववर्णाश्रमधर्मो यः सहातव्यो न केनचित्। परधर्मो न चाचर्यो न च पाखण्डकल्पितः। कृष्णभक्तैः स्वधर्माद्वा पतनं यस्य वाक्यतः। स्यात्तन्मुखान्न वैश्रव्या कथा वार्ताश्च वा प्रभोः। स्वपरद्रोहजननं सत्यं भाष्यं न कर्भिजित्। कृतघ्नसङ्घस्तक्तव्यो लुञ्चाग्राह्या न कस्यचित्। चोरपापे व्यसनिनां सङ्गः पाखण्डिनां तथा। कामिनां च न कर्तव्यो जनवञ्चनकर्मणाम्। भक्तिं वा ज्ञानमालम्य स्त्रीद्रव्यरसलोलुभाः। पापे प्रवर्तमानाः स्युः कार्यस्तेषां न सङ्गमः। कृष्णकृष्णावताराणां खण्डनं यत्र युक्तिभिः। कृतं स्यात्तानि शास्त्राणि न मान्यानि कदाचन। अगालितं न पातव्यं पानीयं च पयस्तथा। स्नानादिनैव कर्तव्यं सूक्ष्मजन्तुमयं भसा। यदौषधं च सुरया सम्पृक्तं पललेन वा। अज्ञातवृत्तवैद्येन दत्तं चाद्यं न तत्परितम्। स्थानेषु लोकशास्त्राभ्यां निषिद्धेषु कदाचन। मलमूत्रोत्सर्जनं च न कार्यं स्त्रीवनं तथा। अद्वारेण न निर्गम्यं प्रवेष्टव्यं न तेन च। स्थाने सस्वामिके वा सत्कार्यो पृष्ट्वा न तत्पतिम्। ज्ञानवार्ता श्रुतिर्नार्या मुखात् कार्या न पुरुषैः। न विवादस्त्रिया कार्या न राज्ञा न च तज्जनैः। अपमानो न कर्तव्यो गुरूणां च वरीयसाम्। लोके प्रतिष्ठितानां च विदुषां शस्त्रधारिणाम्। कार्यं न सहसा किञ्चित् कार्यो धर्मस्तु सत्वरम्। पाठनीयाधीतविद्या कार्यः सङ्गोऽन्वहं सताम्। गुरुदेवनुपेक्षार्थं न गम्यं रिक्तपाणिभिः। विश्वासघातो न कार्यः स्वश्लाघा स्वमुखेन च। यस्मिन् परिहितेऽपि स्युर्दश्यान्यङ्गानि चात्मनः। तदुष्यं वसनं नैव परिधार्यं मदश्रितैः। धर्मेण रहिता कृष्णभक्तिः कार्या न सर्वथा। अग्ननिन्दाभयानैव त्याज्यं श्रीकृष्णसेवनम्। उत्सवाहेषु नित्यं च कृष्णमन्दिरमागतैः। पुंभिः वनितास्तत्र ताभिश्च पुरुषाः। कृष्णदीक्षां गुरौ प्राप्तैस्तुलसीमालिके गले। धार्ये नित्यं चोर्ध्वपुण्ड्रं ललाटादौ द्विजातिभिः। तत्तु गोपी चन्दनेन चन्दनेनाथवा हरेः। कार्यं पूजावशिष्टेन केशरादियुतेन च। तन्मध्येव कर्तव्यः पुण्ड्रद्रव्येण चन्द्रकः। कुङ्कुमेनाथवा वृत्तो राधा लक्ष्मीप्रसादिना। सच्छुद्रा कृष्णभक्तायैतैस्तु मालोर्ध्वपुण्ड्रके। द्विजातिवद्धारणीये निजधर्मेषु संस्थितैः। भक्तैस्तदितरैर्माले चन्दनादिन्धनोद्भवे। धार्ये कण्ठे ललाटेऽथं कार्यं केवलचन्द्रकः। त्रिपुण्ड्ररुद्राक्षधृतिर्येषां स्यात् स्वकुलागता। तैस्तु विप्रादिभिः क्वापि न त्याज्या सा मदाश्रितैः। एकात्म्यमेव विज्ञेयं नारायणमहेशयोः। उभयोर्ब्रह्मरूपेण वेदेषु प्रतिपादनात्। शास्त्रोक्तापद्धर्मो यः सत्त्वल्पापदिकर्हित। मदाश्रितैर्मुख्यतया ग्रहीतव्यो न मानवैः। प्रत्यहं तु प्रबोद्धव्यं पूर्वमेवोदयद्रवेः। विधाय कृष्णस्मरणं कार्यः शौचविधिस्ततः। उपविश्यैव चैकत्र कर्तव्यं दन्तधावनम्। स्नात्वा शुच्यम्बुना धौते परिधार्ये च वाससि। उपविश्य ततः शुद्धासने शुचिभूतले। असङ्कीर्ण उपस्पृश्यं प्राङ्मुखं वत्तरामुखम्। कर्तव्यमूर्ध्वपुण्ड्रं च कुम्भिरेव सचन्द्रकम्। कार्यः सधवनारीभिर्भाले कुङ्कुमचन्द्रकः। पुण्ड्रं वा चन्द्रको भाले न कार्यो मृतनाथया। मनसा पूजनं कार्यं ततः कृष्णस्य चाखिलैः। प्रणम्य राधा कृष्णस्य लेख्यार्थां ततयादरात्। शक्त्या जपित्वा तन्मन्त्रं कर्तव्यं व्यावहारिकम्। ये त्वं वरीशवद्भक्ताः शुरिहात्मनिवेदिनः। तैश्च मानसपूजान्तं कार्यमुक्तक्रमेण वै। शैली वा धातुजामूर्तिः शालग्रामूर्त्येव तैः। द्रव्यैर्यथार्थैः कृष्णस्य जप्योऽथाष्टाक्षरो मनुः। स्तोत्रादेरथ कृष्णस्य पाठः कार्यः स्वशक्तितः। तथा न धीतगीर्वाणैः कार्यं तन्नाम कीर्तनम्। हरेर्विधाय नैवेद्यं भोज्यं प्रासादिकं ततः। कृष्णसेवा परे प्रीत्या भवितव्यं च तैः सदा। प्रोक्ता सगुणस्ते निर्गुणा भक्ता निर्गुणस्य हरेर्यतः। सम्बन्धात् क्रिया सर्वा भवन्त्येव हि निर्गुणाः। भक्तैरेतैस्तु कृष्णाय नर्पितं वार्यपि क्वचित्। न पेयं नैव भक्ष्यं च पत्रकन्दफलाद्यपि। सर्वैरसक्तौ वार्धक्याद्गरीयस्यापदाथवा। भक्ताय कृष्णमन्यस्मै दत्त्वा वृत्त्यं यथा बलम्। आचार्येणैव दत्तं यदश्च तेन प्रतिष्ठितम्। कृष्णस्वरूपं तत्सेवं वन्दमेवेतरत्तु यत्। भगवन्मन्दिरं सर्वैः सायं गन्तव्यमन्वहम्। नाम सङ्कीर्तनं कार्यं तत्रौच्चैराधिकापतेः। कार्यास्तस्य कथा वार्ता श्रव्याश्च परमादरात्। वादित्रसहितं कार्यं कृष्णकीर्तनमुत्सवे। प्रत्यहं कार्यमित्थं हि सर्वैरपि मदाश्रितैः। संस्कृतप्राकृतग्रन्थाभ्यासश्चापि यथामति। यादृशैर्यो गुणैर्युक्तस्तादृशेष तु कर्मणि। योजनीया विचार्यैव नान्यथा तु कदाचन। अन्नवस्त्रादिभिः सर्वैः स्वकीया परिचारकाः। सम्भावनीया सततं यथा योग्यं यथा धनम्। यद्रगुणो यः पुरुषस्तादृशावचनेन सह। देशकालानुसारेण भाषणीयो न चान्यथा। गुरुभूपालवर्षिष्ठस्त्यागि विद्वत्तपस्विनाम्। अभ्युत्थानादिना कार्यः सन्मानो विनयन्वितैः। नौरो कृत्वा पादमेकं गुरुदेव नृपन्तिके। उपवेश्यं सभायां च जानु बद्ध्वा न वाससा। विवादो नैव कर्तव्यः स्वाचार्येण सह क्वचित्। पूज्योन्नधनवस्त्रादेर्यथा शक्ति स चाखिलैः। तमायान्तं निशम्यासु प्रत्युद्गन्तव्यमादरात्। तस्मिन् यात्तनुगम्यं च ग्रामान्तावधिमच्छ्रितैः। अपि भूरिफलं कर्म धर्मापेतं भवेद्यदि। आचर्यं तर्हि तन्नैव धर्मः सर्वार्थदोऽस्ति। पूर्वैर्महद्भिरपि यत् अधर्माचरणं क्वचित्। कृतं स्यात् तत्तु न ग्राह्यं ग्राह्यो धर्मस्तु तत्कृतः। गुह्यवार्ता तु कस्यापि प्रकाश्या नैव कुत्रचित्। समदृष्ट्या न कार्यश्च यथा हार्चाव्यतिक्रमः। विशेषनियमो धार्यश्चातुर्मास्येऽखिलैरपि। एकस्मिन् श्रावणे मासि सत्त्वशक्तैस्तु मानवैः। विष्णोः कथाया श्रवणं वाचनं गुणकीर्तनम्। महापूजा मन्त्रजपस्तोत्रपाठप्रदक्षिणाः। साष्टाङ्गप्रणतिश्चेति नियमायुत्तमा मताः। एतेष्वेकतमो भक्त्या धारणीयो विशेषतः। एकादशीनां सर्वासां कर्तव्यं व्रतमादरात्। कृष्णजन्मदिनानां च शिवरात्रेश्च सत्सवम्। उपवासदिने त्याज्या दिवा निद्रा प्रयत्नतः। उपवासस्तया नैषेन्मैथुनेनैव यन्नृणाम्। सर्ववैष्णवराजश्रीवल्लभाचार्यनन्दनः। श्रीविठ्ठलेश कृतवान्यं व्रतोत्सवनिर्णयम्। कार्यास्तमनुसृत्यैव सर्व एव व्रतोत्सवाः। सेवारीतिश्च कृष्णस्य ग्राह्या तदुदितैव हि। कर्तव्या द्वारिका मुख्यतीर्थयात्रा यथाविधि। सर्वैरपि यथा शक्ति भाव्यं दीनेषु वत्सलैः। विष्णुश्रियो गणपतिः पार्वती च दिवाकरः। एता पूज्यतया मान्या देवता पञ्चमामकैः। भूतादिवद्रवे क्वापि वर्म नारायणात्मकम्। जप्यं च हनुमन्मन्त्रो जप्यो न क्षुद्रदैवतः। रवेरिन्दोश्चोपरागे जायमाने पराक्रियाः। हित्वा सुसुतिभिः सर्वैः कार्यकृष्णमनुर्जपः। जातायामथ तन्मुक्तौ कृत्वा स्नानं सतैलकम्। देयं दानं गृहिजनैः शक्त्यान्यैश्वर्य ईश्वरः। जन्मा शौचं मृता शौचं स्वसम्बन्धानुसारतः। पालनीयं यथा शास्त्रं चातुर्वर्ण्यधनिर्मम। भाव्यं समदमक्षान्ति सन्तोषादिगुणान्वितैः। ब्राह्मणैः शौर्यधैर्यादिगुणोपेतैश्च बाहुजैः। वैश्यैश्च कृषिवाणिज्यकुशीदमुखवृत्तिभिः। भवितव्यं तथा शूद्रैर्द्विजसेवादिवृत्तिभिः। संस्काराश्चाहिकं साद्धं यथा कालं यथा धनम्। स्वस्वगृह्यानुसारेण कर्तव्यं च द्विजन्मभिः। अज्ञानाज्ज्ञानतो वापि गुरुवा लघुपातकम्। क्वापि स्यात्तर्हिं तत्प्रायश्चित्तं कार्यं स्वशक्तितः। वेदाश्च व्याससूत्राणि श्रीमद्भागवताभिधम्। पुराणं भारते तु श्रीविष्णोर्नाम सहस्रकम्। तथा श्रीभगवद्गीता नीतिश्च विदुरोदिता। श्रीवासुदेव माहात्म्यं स्कन्दवैष्णवखण्डकम्। धर्मशास्त्रान्तर्गता च याज्ञवल्क्यर्षे स्मृतिः। एतान्यष्टममेष्टानि सच्छास्त्राणि भवन्ति हि। स्वहितेच्छुभिरेतानि मच्छिष्यै सकलैरपि। श्रोतव्यान्यथ पाठ्यानि कथनीयानि च द्विजैः। तत्राचारव्यवहृति निष्कृतानां च निर्णये। ग्राह्यामिताक्षरोपेता याज्ञवल्क्यस्य च स्मृतिः। श्रीमद्भागवतस्यैषु स्कन्धो दशमपञ्चमौ। सर्वाधिकतया ज्ञेयो कृष्णमाहात्म्यबुद्धये। दशमपञ्चमस्कन्धो याज्ञवल्क्यस्य च स्मृतिः। भक्तिशास्त्रं योगशास्त्रं धर्मशास्त्रं क्रमेण मे। शारीरकाणां भगवद्गीतायाश्चावगम्यताम्। रामानुजाचार्यकृतं भाष्यमाध्यात्मिकं मम। एतेषु यानि वाक्यानि श्रीकृष्णस्य वृषस्य च अत्युत्कर्षपराणि स्युस्तथा भक्तिविरागयोः। मन्तव्यानि प्रधानानि तन्येवेतरवाक्यतः। धर्मेण सहिता कृष्णभक्तिः कार्येति तद्रहः। धर्मो ज्ञेयः सदाचारः श्रुतिस्मृत्युपपादितः। महात्म्यज्ञानयुग्भूरि स्नेहो भक्तिश्च माधवे। वैराग्यं ज्ञेयमप्रीति श्रीकृष्णेतरवस्तुषु। ज्ञानं च जीवमाये स रूपाणां सुष्ठु वेदनम्। हृत्स्थाणुसूक्ष्मश्चिद्रूपो ज्ञाता व्याप्याखिलं तनुम्। ज्ञानशक्त्या स्थितो जीवो ज्ञेयोच्छेद्यादिलक्षणः। त्रिगुणात्मा तमः कृष्णशक्तिर्देहतदीययोः। जीवस्य चाहं ममता हेतुर्मायावगम्यताम्। हृदये जीववज्जीवे यन्तर्यामितया स्थितः। ज्ञेयः स्वतन्त्र ईशोऽसौ सर्वकर्मफलप्रदः। स श्रीकृष्णः परं ब्रह्म भगवान् पुरुषोत्तमः। उपास्यैष्टदेवो नः सर्वाविर्भावकारणम्। स राधया युतो ज्ञेयो राधाकृष्ण इति प्रभुः। रुक्मिण्या रमयोपेतो लक्ष्मीनारायणः स हि। ज्ञेयोऽर्जुनेन युक्तोऽसौ नरनारायणाभिधः। बलभद्रादियोगेन तत्तन्नामोच्यते स च। एते राधादयो भक्तास्तस्य स्युः पार्श्वतः क्वचित्। क्वचित्तदङ्गेति स्नेहात् स तु ज्ञेयस्तदैकलः। अतश्चास्य स्वरूपेषु भेदो ज्ञेयो न सर्वथा। चतुरादिभुजत्वं तु द्विबाहोस्तस्य चैच्छिकम्। तस्यैव सर्वथा भक्तिः कर्तव्यामनुजैर्भुवि। निःश्रेयसकरं किञ्चित् ततोऽन्यन्येति दृश्यताम्। गुणिनां गुणवत्ताया ज्ञेयं ह्येतत्परं फलम्। कृष्णे भक्तिश्च सत्सङ्गोऽन्यथा यान्ति विदोऽप्यधः। कृष्णस्तदवताराश्च ध्येयास्तत्प्रतिमापि च। न तु जीवाहृदेवाद्य भक्ता ब्रह्मविदोऽपि च। निजात्मानं ब्रह्मरूपं देहत्रयविलक्षणम्। विभाव्यतेन कर्तव्या भक्तिः कृष्णस्य सर्वदा। श्रव्य श्रीमद्भागवत दशमस्कन्धयादरात्। प्रत्यहं वा सकृद्वर्षै वर्षै वाच्योऽथ पण्डितैः। कारणीया पुरश्चर्या पुण्यस्थानेश्च शक्तितः। विष्णुनाम सहस्रादेश्चापि कार्यर्थितप्रदा। देव्यामापदि कष्टायां मानुष्यां वा गदादिषु। यथा स्वपररक्षा स्यात् तथा वृत्त्यं न तन्यथा। देशकालवयो वित्तजातिशक्त्यनुसारतः। आचारो व्यवहारश्च निःसृतं चावधार्यताम्। मतं विशिष्टाद्वैतं मे गोलोको धाम चर्चितम्। तत्र ब्रह्मात्मना कृष्ण सेवा मुक्तिश्च गम्यताम्। एते साधारणा धर्मा पुंसां स्त्रीणां च सर्वतः। मदाश्रितानां कथिता विशेषानथ कीर्तये। मज्ज्येष्ठा वरदभ्रातुः तु कदाचन। स्वासन्न सम्बन्धहीना नोपदेश्या हि योषितः। न स्पृष्टव्यास्तथा क्वापि भाषणीयास्तथा न हि। क्रौर्यं कार्यं न कस्मिंश्चिन्न्यासो रक्ष्यो न कस्यचित्। प्रतिभूत्वं न कस्यापि कार्यं च व्यावहारिके। भिक्षया पदतिक्रम्या न तु कार्यं ऋणं क्वचित्। स्वशिष्यार्पितधान्यश्च कर्तव्यो विक्रयो न च। जीर्णं दत्त्वा नवीनं तु ग्राह्यं तन्नेष विक्रयः। भाद्रशुक्लचतुर्थ्यां च कार्यं विघ्नेश पूजनम्। ईशकृष्णचतुर्दश्यां कार्यार्चा च हनुमतः। मदाश्रितानां सर्वेषां धर्मरक्षणहेतवे। गुरुत्वे स्थापिताभ्यां च ताभ्यां दीक्षा मुमुक्षवः। यथाधिकारं संस्थाप्य स्वे स्वे धर्मे निजाश्रिताः। मान्याः सन्तश्च कर्तव्यः सच्छास्त्राभ्यासयादरात्। मया प्रतिष्ठापितानां मन्दिरेषु महत्सु च। लक्ष्मीनारायणादीनां सेवा कार्या यथाविधि। भगवन्मन्दिरं प्राप्तो यौनार्थी कोऽपि मानवः। आदरात् स सम्भाव्यो दानेनान्यस्य शक्तितः। संस्थाप्य विप्रं विद्वांसं पाठशालां विधाप्य च। प्रवर्तनीया सद्विद्या भुवि यत्सुकृतं महत्। अथैतयोस्तु भार्याभ्यामाज्ञया पत्युरात्मनः। कृष्णमन्त्रोपदेशश्च कर्तव्यः स्त्रीभ्य एव हि। स्वासन्न सम्बन्धहीना नरास्ताभ्यां तु कर्हिजित्। न स्पृष्टव्या न भाष्याश्च तेभ्यो दर्शं मुखं न च। गृहाख्याश्रमिणो ये स्युः पुरुषा मदुपाश्रिताः। स्वासन्न सम्बन्धहीना न स्पृश्या विधवाश्च तैः। मात्रा स्वस्त्रा दुहित्रा वा विजने तु वयस्थया। अनापदि न तैस्थेयं कार्यं दानं न योषितः। प्रसङ्गो व्यवहारेण यस्या केनापि भूपतेः। भवेत्तस्या स्त्रिया कार्यप्रसङ्गो नैव सर्वथा। अन्नाद्यैः शक्तितोऽभ्यर्च अतिथिस्तैर्गुहागतः। दैवं पैत्रं यथा शक्ति कर्तव्यं च यथोचितम्। यावज्जीवं च शुश्रूषा कार्या मातुर्पितुर्गुरोः। रोगार्तस्य मनुष्यस्य यथा शक्ति च मामकैः। यथा शक्त्युद्यमः कार्यो निजवर्णाश्रमोदितः। मुष्मच्छेदो न कर्तव्यो वृषस्य कृषिवृत्तिभिः। यथा शक्ति यथा कालं सङ्ग्रहोन्न धनस्य तैः। यावध्ययं च कर्तव्यः पशुमद्भिस्तृणस्य च। गवादीनां पशूनां च तृणतोयादिभिर्यदि। सम्भावनं भवेत् स्वेन रक्ष्यास्ते तर्हि नान्यथा। ससाक्ष्यमन्तरालेखं पुत्रमित्रादिनापि च। भुवि तदानादानाभ्यां व्यवहारं न कर्हिजित्। कार्ये वैवाहिके स्वस्य नरस्य वाप्यधनस्य तु। भाषाबन्धो न कर्तव्यस्य साक्ष्यं लेखमन्तरा। आयद्रव्यानुसारेण व्ययः कार्यो हि सर्वदा। अन्यथा तु महादुःखं भवेदित्यवधार्यताम्। द्रव्यस्यायो भवेद्यावान् व्ययो वा व्यावहारिके। तौ संस्मृत्य स्वयं लेखो स्वक्षरे प्रतिवासरम्। निजवृत्त्युद्यमप्राप्तधनधान्यादितस्तदैः। अर्प्यो दशांश कृष्णाय विंशं स्वस्तिह दुर्बलैः। एकादशी मुखानाम् च व्रतानाम् निजशक्तितः। उद्यापनम् यथा शास्त्रम् कर्तव्यम् चिन्तितार्थदम्। कर्तव्यम् कारणीयम् वा श्रावणे मासि सर्वथा। बिल्वपत्रादिभिः प्रीत्या श्रीमहादेव पूजनम्। स्वाचार्यान्नऋणम् ग्राह्यम् श्रीकृष्णस्य च मन्दिरात्। ताभ्याम् सव्यवहारार्थम् पात्रभुंसाम् शुकादि च। श्रीकृष्णगुरुसाधूनाम् दर्शनार्थम् गतौ पथि। तत्स्थानेषु न तग्राह्यम् परान्नम् निजपुण्यहृत। प्रतिज्ञातम् धनम् देयम् यस्यात् तत्कर्मकारिणे। न गोप्यमृणशुद्ध्यादिव्यवहारम् न दुर्जनैः। दुष्कालश्च रिपूणाम् वा नृपस्योपद्रवेण वा। लज्जाधनप्राणनाशप्राप्तः स्याद्यत्र सर्वथा। मूलदेशोऽपि सस्वेषाम् सद्य एव विचक्षणैः। त्याज्यो मदाश्रितैस्थेयम् गत्वा देशान्तरम् सुखम्। आढ्यैस्तु गृहिणी कार्या अहिंसा वैष्णवामखाः। तीर्थेषु पर्वसु तथा भोज्या विप्राश्च साधवः। महोत्सवा भगवतः कर्तव्या मन्दिरेषु तैः। देयानि पात्रविप्रेभ्यो दानानि विविधानि च। मदाश्रितैर्नृपैर्धर्मशास्त्रमाश्रित्य चाखिलाः। प्रजा स्वापुत्रवत्पाल्या धर्मस्थाप्यो धरातले। राज्याङ्गोपायसन्वर्गा ज्ञेयास्तीर्थानि चाभ्यसा। व्यवहारविदः सभ्या दण्ड्या दण्ड्याश्च लक्षणैः। सभर्तुकाभिर्नारीभिः सेव्यः स्वपतिरीशवत। अन्धो रोगी दरिद्रो वा षण्ढो वाच्यम् न दुर्बलः। रूपयौवनयुक्तस्य गुणिनोऽन्यरनस्य तु। प्रसङ्गो नैव कर्तव्यस्ताभिः साहजिकोऽपि च। नरेक्षणाभ्यूरुकुचा नुत्तरीया च नो भवेत्। साध्वी स्त्री न च भण्डेक्षा न निर्लज्जादिसङ्गिनी। भूषासदम् सुमधुतिः परगेहोपवेशनम्। त्याज्यम् हास्यादि च स्त्रीभिः पत्यौ देशान्तरम् गते। विधवाभिस्तु योषाभिः सेव्यः पतिधिया हरिः। आज्ञायाम् पितृपुत्रादैर्भृत्यम् स्वातन्त्र्यतो न तु। स्वासन्नसम्बन्धहीना नरास्पृश्या न कर्हिजित। तरुणैस्तैश्च तारुण्यैर्भाष्यम् नावश्यकम् विना। स्तनन्धयस्य नुस्पर्शे न दोषोऽस्ति पशोरिव। आवश्यके च वृद्धस्य स्पर्शे तेन च भाषणे। विद्यानासन्न सम्बन्धात्ताभिः पाठ्या न कापि नुः। व्रतोपवासै कर्तव्यो मुहुर्देहदमस्तथा। धनम् च धर्मकार्येऽपि स्वनिर्वाहोपयोगि यत्। देयम् ताभिर्न तक्वापि देयम् चेदधिकम् तदा। कार्यश्च सकृदाहारस्ताभिः शापस्तु भूतले। मैथुनासक्तयोर्वीक्षा क्वापि कार्या न देहिनोः। वेशो न धार्यस्ताभिश्च सुवासिन्या स्त्रियस्तथा। न्यासिन्या वीतरागाया विकृतश्च न गर्हिजित। सङ्गो न गर्भपातिन्या स्पर्शः कार्यश्च योषितः। शृङ्गारवार्ता नृणाम् कार्या श्रव्या न वैक्वजित। निजसम्बन्धिभिरपि तारुण्यै तरुणै नरैः। साकम् रहसि न स्थेयम् ताभिरापदमन्तरा। न होलाखेलनम् कार्यम् न भूषादेश्च धारणम्। न धातुसूत्रयुक्सूक्ष्मवस्त्रादेरपि कर्हिजित। सधवा विधवाभिश्च न स्नातव्यम् निरम्बरम्। स्वरजो दर्शनम् स्त्रीभिर्गोपनीयम् न सर्वथा। मनुष्यम् चांशुकादीनि नारी क्वापि रजस्वला। दिनत्रयम् स्पृशन्नैव स्नात्वा तुर्ये सा स्पृशेत्। नैष्ठिकौ व्रतवन्तो ये वर्णिनो मदुपाश्रयाः। ते स्पृश्या न स्त्रियो भाष्या न च वीक्षाश्च ताधिया। तासाम् वार्ता न कर्तव्या न श्रव्याश्च कदाचन। तत्पादचारस्थानेषु न च स्नानादिका क्रियाः। देवता प्रतिमां हित्वा लेख्या काष्ठादिजापि वा। न योषित् प्रतिमा स्पृश्या न वीक्षा बुद्धिपूर्वकम्। न स्त्री प्रतिकृतिः कार्या न स्पृश्यं योषितं शुकम्। न वीक्षं मैथुनपरं प्राणिमात्रं च तेर्धिया। न स्पृश्यो नैक्षणीयस्य नारी वेषधरः पुमान्। न कार्यं स्त्री समुद्दिश्य भगवद्गुणकीर्तनम्। ब्रह्मचर्यव्रतत्यागपरं वाक्यं गुरोरपि। तेन मान्यं सदास्थेयं धीरैस्तुष्टैरमानिभिः। स्वातिनैकट्यमायान्ति प्रसभं वनिता तु या। निवारणीया सा भास्य तिरस्कृत्यापि वाद्रुतम्। प्राणापद्युपपन्नायां स्त्रीणां स्वेषां च वाक्वदिता। तदा स्पृष्टापि तद्रक्षा कार्या सम्भाष्यताश्च वा। तैलाभ्यङ्गो न कर्तव्यो न धार्यं चायुधं तथा। वेषो न विकृतो धार्यो जेतव्या रसना च तैः। परिवेषणकर्त्री स्याद्यत्र स्त्री विप्रवेश्मने। न गम्यं तत्र भिक्षार्थं गन्तव्यमितरत्र तु। अभ्यासो वेदशास्त्राणां कार्यश्च गुरुसेवनम्। वज्रस्त्रीणामि वस्त्रेण पुंसां सङ्गश्च तैः सदा। चर्मवारि न वेपेयं जात्या विप्रेण केनचित्। पलाण्डुलशुनाद्यं च तेन भक्ष्यं न सर्वथा। स्नानं सन्ध्यां च गायत्री जपं श्रीविष्णुपूजनम्। अकृत्वा वैश्वदेयं च कर्तव्यं नैव भोजनम्। साधवो यथ ते सर्वे नैष्ठिकब्रह्मचारिवत। स्त्रीस्त्रेण सङ्गादिवज्यं जेतव्याश्चान्तरारयः। सर्वेन्द्रियाणि ध्येयानि रसना तु विशेषतः। न द्रव्यसङ्ग्रहः कार्यः कारणीयो न केनचित्। न्यासो रक्ष्यो न कस्यापि धैर्यं त्याज्यं न कर्हिचित्। न प्रवेशयितव्या च स्वावासे स्त्री कदाचन। न सङ्घविना रात्रौ चलितव्यमनापदि। एकाकि भिन्न गन्तव्यं तथा क्वापि विना पदम्। अनर्ध्यं चित्रितं वासः कुसुम्भाद्यैश्च रञ्जितम्। न धार्यं च महावस्त्रं प्राप्तमन्यच्छयापि तत्। भिक्षां सभामिना नैव गन्तव्यं गृहिणो गृहम्। व्यर्थः कालो न नेतव्यो भक्तिं भगवतो विना। पुमानेव भवेद्यत्र पक्वान्न परिवेषणः। ईक्षणादि भवेन्नैव यत्र स्त्रीणां च सर्वथा। तत्र गृहि गृहे भोक्तुं गन्तव्यं साधुभिर्मम। अन्यथा मानमर्थित्वा पाकः कायं स्वयं च तैः। आर्षभो भरतः पूर्वं जडविप्रो यथा भुवि। अवर्ततात्र परमहंसे वृत्त्यं तथैव तैः। वर्णिभिः साधुभिश्चैतैः वर्जनीयं प्रयत्नतः। ताम्बूलस्य हि फेनस्य तमालादेश्च भक्षणम्। संस्कारेषु न भोक्तव्यं गर्भाधानमुखे श्रुतैः। प्रेतश्राद्धेषु सर्वेषु श्राद्धे च द्वादशाहिके। दिवाश्रापो न कर्तव्यो रोगाद्यापदमन्तरा। ग्राम्यवार्ता न कार्या च न श्रव्या बुद्धिपूर्वकम्। स्वप्यं न तैश्च खट्वायां विना रोगादिमापदम्। निश्छद्मवर्तितव्यं च साधूनामग्रतः सदा। गालिदानं ताडनं च कृतं कुमतिभिर्जनैः। क्षन्तव्यमेव सर्वेषां चिन्तनीयं हितं च तैः। दूतकर्म न कर्तव्यं पैशुनं चारकर्म च। देहे हन्ता च ममता न कार्यां वदनादिषु। इति संक्षेपतो धर्माः सर्वेषां लिखिता मया। साम्प्रदायिकग्रन्थेभ्यो ज्ञेय एषां तु विस्तरः। सच्छास्त्राणां समुद्धृत्य सर्वेषां सारमात्मना। पत्रीयं लिखितान् नृणामभीष्टफलदायिनी। इमामेव ततो नित्यमनुसृत्य ममाश्रितैः। यतात्मभिर्वर्तितव्यं न तु स्वैरं कदाचन। वर्तिष्यन्ते य इत्थं हि पुरुषायोषितस्तथा। ते धर्मादिचतुर्वर्गसिद्धिं प्राप्स्यन्ति निश्चितम्। नेत्थं याचरिष्यन्ति ते त्वस्मत्सम्प्रदायतः। बहिर्भूता इति ज्ञेयं स्त्री पुंसैः साम्प्रदायिकैः। शिक्षापत्र्या प्रतिदिनं पाठोऽस्यामदुपाश्रितैः। कर्तव्यो नक्षरग्नैस्तु श्रावणं कार्यमादरात्। वक्रभावे तु पूजैव कार्यास्या प्रतिवासरम्। मद्रूपमिति मद्वाणी मान्येयं परमादरात्। युक्ताय सम्पदा देव्या दातव्येयं तु पत्रिका। आसुर्या सम्पदाढ्याय पुंसे देयानकर्हिदित। विक्रमार्कशकस्याब्दे नेत्राष्टवसु भूमिते। वसन्ताद्यदिने शिक्षा पत्रीयं लिखिता शुभा। निजाश्रितानां सकलार्तिहन्ता सधर्मभक्तेरवनं विधाता। दाता सुखानां मनसेप्सितानां तनोतु कृष्णाखिलमङ्गलं नः।